सिद्धिश्रीमन्महागणाधिपतये नमः। लक्ष्मीनारायणाभ्यां नमः। उमामहेश्वराभ्यां नमः। श्रीमहाकाली श्रीमहालक्ष्मी श्रीमहासरस्वती राजराजेश्वर्यै नमः। अथ विष्णु सहस्रनाम स्तोत्रम्। भगवान नारायण की असीम अनुकंपा से पुरुषोत्तम मास के अंतर्गत भगवान विष्णु का सहस्त्रनाम पाठ अश्लोकबद्ध सहित सभी भक्तों को सुनने की इच्छा से कुछ भावार्थ सहित मैं प्रस्तुत कर रहा हूँ, जिससे भक्तों का कल्याण हो और भगवान विष्णु सभी का मनोरथ पूर्ण करें। वसुदेवं सुतं देव कंसचारुणमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरु। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगविर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथ। सभी लोकों के एकमात्र स्वामी, भवभय को हरने वाले भगवान विष्णु के मैं शरण में हूँ, जो शांत स्वरूप होते हुए शेषनाग पर शयन करते हैं। शेषनाग ही जिनकी सैया है, ऐसे कमलनाभ सुरेश्वर जो संसार के आधार हैं, आकाश सदृश निर्लेप मेघवर्ण और दिव्य शरीर से युक्त हैं, और जो लक्ष्मी जी के आनंद को बढ़ाने वाले हैं, कमल नयन और योगियों के द्वारा ध्यान गम्य हैं, योगी जन के हृदय में निवास करने वाले हैं। उन चार भुजाओं से युक्त भगवान विष्णु को मैं सिर झुकाकर प्रणाम करता हूँ, जो शंख चक्र धारण किए हुए किरीट और कुंडलों से विभूषित हैं, पीतांबर ओढ़े हुए हैं, सुंदर कमल के तुल्य जिनके नेत्र हैं, जिनके हार युक्त वक्षस्थल पर कौस्तुभमणि अनूठी शोभा विद्यमान है, जिनके स्मरण मात्र से ही मनुष्य जन्म एवं संसार के बंधन से मुक्त हो जाते हैं, ऐसे प्रभु विष्णु को मैं बारंबार नमस्कार प्रणाम करता हूँ। समस्त प्राणियों के आदि पुरुष, पृथ्वी को धारण करने वाले, अनेक रूपों से विश्व में व्याप्त प्रभु विष्णु जी को बारंबार शाश्वत नमन है। यस्य स्मरणमात्रेण जन्म संसार बंधनात् विमुच्येत नमस्तस्मै विष्णवे प्रभु विष्णवे नमः। समस्तभूतानाम् आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभु विष्णवे। वैशम्पायनुवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वसा युधिष्ठिरः शान्तनं पुनरेवाभ्यभासत। युधिष्ठिरवाच किमेकं दैवतं लोके किं वायवेकं परायणम् अस्तवन्तकं कर्मचन्तं प्रापुरमानवा शुभम्। को धर्मा सर्वधर्माणां भवतः परमो मता किं जपन्नमुच्येत जन्तुर्जन्म संसारबन्धनात्। भीष्मवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमम् अस्तवानां सहस्रेणं पुरुष सततो स्थितः। त्वमेव चार्या नित्यं भक्त्या पुरुषमव्ययं ध्यायन्तस्तु यजमानस्त्वमेव च। अनादिनिधनं विष्णुं सर्वलोकं महेश्वरं लोकाध्यक्षं स्तव नित्यं सर्वदुःखादिको भवेत्। जायते तिष्ठति विविधते विपरिमणे अक्षपते विनश्यति। विकारों से रहित होने के कारण, जन्म मृत्यु से रहित व्यापक होने से विष्णु जगन नियंता ब्रह्मादि देवों के स्वामी सर्वलोक महेश्वर ज्ञान दृष्टि से अस्थावर जंगात्मक संसार का प्रत्यक्ष करने के कारण लोकाध्यक्ष महाविष्णु की प्रार्थना करने से मनुष्य संपूर्ण दुखों से मुक्ति पा जाता है। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतो भूतभुवं। ब्रह्मा ब्राह्मण तप तथा श्रुति के हितकारी होने से जो ब्रह्मण्य है, सभी धर्मों के ज्ञाता हैं, अपनी शक्ति से प्रविष्ट होकर मनुष्यों की कीर्ति में जो बुद्धि करने वाले हैं, लोकों पर प्रभुत्व रखने वाले, संसार से प्रार्थित होने के कारण संसार के नाथ हैं, जो प्राणी मात्र के उद्भव स्थान हैं, परमेश्वर का भजन करने से मनुष्य सभी दुखों से मुक्त हो जाते हैं। एष मे सर्वधर्माणां धर्मोऽधिकतमो मता यद्भक्त्या पुण्डरीकाक्षं स्तवैश्च नेषदः। परमं यो महातेज परमं यो महातपा परमं यो महद्ब्रह्म परमं या परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां योऽव्यो पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिश्च प्रलयं यान्ति पुनरेव व्युगक्षये। शतयुग के लगने पर कल्प के आदि में जिससे समस्त भूत पैदा होते हैं, महाप्रलय होने पर जिसमें समस्त भूत लीन हो जाते हैं। चकार का भाव यह है कि मध्य में जो जिसमें स्थित रहते हैं। भीष्म ने युधिष्ठिर को संबोधित करते हुए कहते हुए कहा, उस लोक प्रधान जगन्नाथ महाविष्णु के पाप और सांसारिक भय को दूर करने वाले हजार नामों को तुम मेरे द्वारा एकाग्रचित होकर के सुनो। तस्य लोक प्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पाप भयापहं। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ॐ विष्णुं विष्णुर्वकटकारो भूतभव्य भवत्प्रभो भूतकृतभूतभूतभावो भूतात्मा भूतभावनं भूतात्मा परमात्मा च मुक्तानां परमागति। अव्यया पुरुष साक्षी क्षेत्रज्ञोऽक्षरेव च। मुक्तानां परमागति, मुक्त पुरुषों के लिए जो अतिशयन सर्वश्रेष्ठ गंतव्य है, जहाँ जाकर पुनः लौटना नहीं होता, वह मुक्तानां परमा गति है। योगो योग विदामने तत्प्रधान पुरुषेश्वरा नारसिंह श्रीमान केशव पुरुषोत्तमा सर्वः सर्वशिवास्थान भूतादि निर्द्रव्या संभवो भावनो भर्ता प्रभो प्रभुरीश्वरः स्वयंभू शंभुरादित्य पुष्कराक्षो महासुना अनादिनिधनो धाता विधाता धातुरुत्तमः। अप्रमेयो हृषीकेश पद्मनाभो मरप्रभो विश्वकर्मा मनत्तष्टुं अस्थविष्टस्तविरो ध्रुवाः। आग्राह सासतकृष्णो लोहिताक्ष प्रदर्दना प्रभूतस्तकुब्धादं पवित्रं मङ्गलं परम्। जिससे लोग पवित्र होते हैं अथवा जो पवित्र करता है, उस देवता का नाम पवित्र है। मंगल कल्याण, कल्याण रूप होने से ब्रह्मा मंगल है और वह मंगल रूप ब्रह्म सबसे उत्कृष्ट है, इसलिए वह मंगलम परमम है। ईशानः प्राणद प्राणो ज्येष्ठा श्रेष्ठा प्रजापति हिरण्यगर्भो भूगर्भो माधवो मधुसूदन ईश्वरो विक्रमी धन्वी मेधावी विक्रमाक्रमा अनुत्तमोदराधर्तम कृतज्ञं कृतरात्मवान् सुरेशा शरणं सरं विस्वरेत प्रजा भवा। अहं संवत्सरो व्याल प्रत्यया समदर्शना अजः सर्वेश्वरा सिद्धः सिद्धिदा सर्वादिरुचितः वृथाकबिरमेयात्मं सर्वयोग विनिश्रितः वसुरसमना सत्या समात्म संहिता समा अमोघ पुण्डरीकाक्षो वृषकर्म वृषाकृते रुद्रो बहुसरा विश्वं विश्वयोनिं सुचिस्रवः अमृता शाश्वतास्थाणुभूरारो महातपः सर्वगा सर्विद्भानुविकृतेको जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदकविः लोकाध्यक्ष सुराध्यक्ष धर्माध्यक्ष कृताकृता चतुरात्म चतुर्व्यूः चतुर्भुजा भ्राषिणीं भोजनं प्रोक्तं सहिष्णु गदादज अनघो विजयो जेता विश्वयोनिं पुनर्वसु उपेन्द्रो वामना प्रासुमोघं शुचिरुचिता अतीन्द्रः सर्गः सर्गो धृतात्मो निमो यमा वेदो वैद्य सदा योगी वीराः माधवो मधो अतीन्द्रियो महामायो महोत्साहो महाबलाः महाबुद्धिर्महावीरो महाशक्ति महादिति अनिदेश वपु श्रीमान् मे आत्मो महादृक् महेशवासो महीभर्ता श्रीनिवासा सतां गति अनिरुद्ध सुरानन्दो गोविन्दो गोविदाम्पति मरीचितमनोहंसा सुवर्णो भुजगोत्तमा हिरण्याभसुतबाह पद्मनाभ प्रजापति अत्युक्तं प्रत्युक्तं सिंहसन्धातं सन्धिमस्तरम् अजोदुष्मं शान्तं विश्वरात्मं सुरारिहा गुरुर्गुरुतमो धामं सत्य सत्य पराक्रमा निमिषो निमिषं स्वाङ्गी वाचस्पतिरुदादधि अग्रणी ग्रामणी श्रीमान्यायी नेता समीरणं सहस्रमूर्धन् विश्वात्मं विसहस्राक्ष सहस्रपात् आवर्तनो निवृत्तात्मं संवृत्तं सम्प्रवर्धना अहं संवर्तको बहिर्निलयो धरणीधरा सुप्रसाद प्रसन्नात्मं विश्वजग विश्वभुग् सत्कर्ता सत्कृतं साधुर्नारायणो नरः असंख्येय प्रमेयात्मं विशिष्टं सृष्टिकक्षिणिः सिद्धार्था सिद्धसङ्कल्पं सिद्धिदा सिद्धसाधनाः वृषाहे वृषभो विष्णु विस्पूर्वं वृषोदरा वृधनो वृधमानश्यं विविक्तं श्रुतिसागरा सुभजो दुर्धरो भागी महेन्द्रो वसुधो वशो नैकरूपी बृहद्रूपं सुविष्णुं प्रकाशनाः ओजस्तेजतिधारं प्रकाशातं वृदापवादम् अस्पष्टरो मन्त्रश्चन्द्राशुम्भुकुर्दते अमृतां सुद्भो भानु एष सबिन्दुं सुरेश्वरा औषधं जगतस्येतो सत्यधर्म पराक्रमं भूतभव्यभवन्नाथ प्रभो प्रभो पावनो नला कामः कामकृतकान्त कामा काम्बद प्रभो युगादिकृतागवर्तो नैकमायो महासना अदृश्योऽव्यक्तरूपश्चं सहस्रं जितनन्दिताः इष्टवशिष्टशिष्टेश शिखण्डी नवसो वृष क्रोधः क्रोधकृत्कर्तं विश्वबाहो महीधरा अच्युतप्रस्थितप्राण प्राणद वासवानुजा अपां निधिष्ठानं प्रमत्तं प्रतिष्ठितं स्कन्ध अस्कन्धरो दुर्यो वरदो वायुवाहना वासुदेवो बृहद्भानुरादित्यं पुरन्दरा अशोकस्तरणस्तारा सुरजनीसुरा अनुकूल सदा वृद्धं पद्वीपद्रमीक्षणाः पद्मनाभोर्बिन्दुक्षं पद्मनाभो सर्वृत सहस्रवृद्धातुं सहस्राक्षो गरुणध्वजा अतुला सर्वो भीमा समयज्ञो हविर्हरि सर्वलक्षणलक्षणो लक्ष्मीमा समृत्युञ्जया भिक्षरो रोहितो मार्गो हेतुदामोदराशः महीधरो महाभागो वेगवान् मितासनः उद्भवासो गणो देवो श्रीगर्भपरमेश्वरा करणं कारणं कर्तुं विकर्तुं गहनो गुहा। व्यवसायो व्यवस्थानं संस्थानास्थानो ध्रुवं परर्धिं परं तुष्टं पुष्टं सुवीक्षणां रामो विरामो विरजो मार्गो नयोन्यः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः। वैकुण्ठ पुरुषप्राण प्राणदा प्रणव पृथो हिरण्यगर्भ सत्सग्नो व्याप्तो वायुरुदोक्षजः। प्राणदा प्रणय काल में प्राणियों का खंडन करते हैं, इसलिए प्राणद हैं, जिसे ओंकार लोग उन्हें प्रणाम करते हैं, इसलिए भगवान प्राण हैं। ऋतुः सुदर्शनः काल परमेष्टि परिग्रह उग्र संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तार अस्थावस्थानं प्रमाणं बीजमव्ययम् अर्थोऽनर्थमहाकोशो महाभोगो महाधना अनिर्वाणं मस्तविष्टुं दुर्गुं महामखा नक्षत्रनेम नक्षत्रे क्षमाचामोपमीयणां यज्ञयज्ञो महायज्ञो कर्तुं सत्रां सतां गति संदर्शि विशुद्धा विमुक्तात्मं सर्वज्ञो ज्ञानमुत्तमम्। सुव्रता सुमुख सौक्ष्म सुघोषं सुगदासुहृद मनोहरो जितक्रोधो वीरबाहु विदारिण स्वापाना सवसो व्यापी नैकात्मं नैकर्म कृतं वत्सरो वत्सलो वत्से रत्नगर्भो धनेश्वराः। धर्मगुप्ता धर्मे सदसत् क्षरमक्षरम् अभिज्ञाता सहस्राक्षं विधातुं कृतलक्षणाः गविस्तने विशस्तस्तं सिंहो भूतमहेश्वरा आदिदेवो महादेवो देवो से देवगुरोः। उत्तरो गोपतिर्गोप्तो ज्ञानगम्या पुरातना शरीरभूतभुक्तुं कपीन्द्रो भूरिदक्षिणा सोपमोऽमृतं सोमं पुरजित्तं पुरुषप्तमा विनियोज्य सत्यसन्धो दशाः साततं पते जीवो विनिता साक्षी मुकुन्दो मितविक्रम अम्बोधिरुदान्तमं महोदधीशयोऽन्तकाः। अजो महारस्वभावभ्यं जितमित्रं प्रमोदनम् आनन्दानन्दनानन्दं सद्धर्म दुर्विक्रमाः। महर्षि कपिलाचार्य कृतज्ञो मेदनीपति त्रिपदा सदा दक्षं महांसकृतान्वित महावराह गोविन्द सुरेशं कनकाङ्गदी गुह्यो गम्भीरो गहनो गुप्तचक्र गदाधरा। वेदाः सङ्गजं कृष्णो चक्षुं धरुणो वारुणो वृक्षो पुष्कराक्षो महासना भगवान् भगवानन्दी वनमाली हलायुधा आदित्यो ज्योतिरादित्यं सहिष्णो गुरुसप्तमाः। सुधन्नं खण्डपरशुद्रणो द्रविडप्रदा दिविस्फुरसदिग्वासो वाचस्पतयोनिजाः त्रिशामा सामग सामो निर्वाणं वेजशं वृषग सन्नादृक्षमं शान्तो निष्ठ शान्तिपरायणाः। शुभाङ्गा सान्ददा तृष्टं कुमुदो कुबलेश्वया गोहितो गोपुत्रगोप्तुं वृषभाक्षो विष्णुप्रियाः। अनिवर्ति निवृत्तात्तं संक्षेप क्षेमकृच्छवः श्रीवत्सवाक्ष श्रीवास श्रीपति श्रीमताम्बरः। श्रीदा श्रीसा श्रीनिवासा श्रीनिधि श्रीविभावना श्रीधरा श्रीकरा श्रेया श्रीमल्लोकात्रयश्रेयः। सूक्ष्म स्वां सदानन्दो नन्दिज्योतिर्गणेश्वरा विजिदात्मं विधेयात्मं सत्कीर्तिं निसंशयः। उदीर सर्वजगदीशं शाश्वतस्थिरः भूषणो भूते विशोको शोकनाशनम् अर्जितामृतं कुम्भो विशुद्धात्वं विशोधनम् अनिरुद्धो प्रतिथ्य प्रद्युम्नो विक्रमाः। कालनेमिनिः वीरं सौनं सौरजनेश्वरा त्रिलोकात्मं त्रिलोकेशं केशवाकेशया हरि कामदेव कामपाल कामे कान्तकृतागम अनदेवो विष्णुं विष्णुं धनञ्जयाः। ब्रह्मण्यो ब्रह्मकृत् ब्रह्मं ब्रह्म ब्रह्मं विवर्धनं ब्रह्मविद्ब्राह्मणो ब्राह्मे ब्राह्मज्ञो ब्राह्मणप्रिया। महाक्रमो महाकर्मं मृगो महातेजो महोरगा महाकर्तुं महायज्ञं महायज्ञो महाहविः। अस्तभ्यं प्रियस्त्रोतं सुतिं स्तोतरणप्रियाः पूर्णा पूरितं पुण्यं पुण्यकीर्तेन नामया। मनोजवस्तीर्थकारो वसुरे तव्यसुप्रदा वसुप्रदो वासुदेव वसुरसुमनाहवे। शतगति शतगति सत्त सद्भूति सत्परायणा सुरसेनजश्रेष्ठं सन्निवासा सुयासा। भूतावासो वासुदेव सर्वासनलोलनं दर्पः दर्पितो दृप्तो दुरार्धतो पराजिताः। विश्वमूर्ति महा।